श्री गणेशाय नमः। श्री अघोरभैरवाय नमः। भैरवी उवाच भगवन् करुणाम्भोधे शास्त्राम्भोनिधिपारग पुरास्माकं वरो दत्तः तं दातुमीक्षमो भव। भैरव उवाच सत्यं पुरा वरो दत्तो वरं वरय पार्वती यत्किञ्चिन्मनःशिष्टं स्यात् तद्ददातु ते क्षमोऽस्म्यहम्। देवी उवाच अघोरस्य महादेव कवचं देवदुर्लभं शीघ्रं मे दयया ब्रूहि यद्यहं प्रेयसी तव। भैरव उवाच अघोरकवचं वक्षि महामन्त्रमयं परं रहस्यं परमं तत्त्वं न चाख्येयं दुरात्मनि विनियोगः। ॐ अस्य श्री अघोरकवचस्य महाकालभैरव ऋषिः अनुष्टुप् छन्दः श्रीकालाग्निरुद्रो देवता क्ष्मीं बीजं क्ष्मां शक्तिः क्ष्मः कीलकं श्री अघोरविद्यासिद्ध्यर्थं कवचपाठे विनियोगः। अघोरमन्त्रः अघोरेभ्योऽथ घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। ॐ अघोरो मे शिवः पातु श्री मे अघोरो ललाटकम्। ह्रीं घोरो मे अवतां नेत्री क्लीं घोरो मे अवताच्छति। संहुतरेभ्यो अवतांग गौक्षीनाशां पातु सर्वतः क्षमा। मुखं पातु मे सर्वो अघोरः सर्वतांगलम्। घोरश्च मे अवतात् स्कन्धौ हस्तौ ज्वलन्नमो अवतु। ज्वलनः पातु मे वक्षः कोक्षिं प्रज्वलरुद्रकः। पार्श्वौ प्रज्वलरूपेभ्यो नाभिं मे अघोररूपधृत्। शिश्नं मे शूलपाणिश्च गुह्यं रुद्रः सदा अवतु। कटिं मे अमृतमूर्तिश्च मेढ्रे अव्यान्नीलकण्ठकः। उरुचन्द्रजटः पातु पातु मे त्रिपुरान्तकः। जङ्घे त्रिलोचनः पातु गुल्फौ याज्ञियरूपवान्। अघोरोऽङ्घ्रि च मे पातु पादौ मे घोरभैरवः। पादादिमूर्धपर्यन्तं घोरात्मा शिवो अवतु। शिरसः पादपर्यन्तं पायान्मे अघोरभैरवः। प्रभाते भैरवः पातु मध्याह्ने वटुको अवतु। सन्ध्यायां च महाकालो निशायां कालभैरवः। अर्धरात्रे स्वयं घोरो निशान्ते अमृतरूपधृत्। पूर्वे मां पातु ऋग्वेदो यजुर्वेदस्तु दक्षिणे। पश्चिमे सामवेदो व्यादुत्तरे अथर्ववेदकः। आग्नेयाम् अग्निरव्यान् मां नैऋत्यां नित्यचेतनः। वायव्यां रौद्ररूपो अव्यादैशान्यां कालशासनः। ऊर्ध्वव्यादूर्ध्वरेताश्च पाताले परमेश्वरः। दशदिक्षु सदा पायात् देवः कालाग्निरुद्रकः। अग्निर्मां पातु कालाग्निर्वायुर्मां वायुभक्षकः। जलादौर्वामुखः पातु पथि मां शङ्करो अवतु। निखण्डं योगधेयो अव्यात् गच्छन्तं वायुरूपभृत्। गृहे सर्वः सदा पातु बहिः पायाद् वृषभध्वजः। सर्वत्र सर्वदा पातु मामघोरोऽथ घोरकः। रणे राजकुले दुर्गे दुर्भिक्षे शत्रुसंसदि। द्यूते मारी भये राष्ट्रे प्रलये वादिना कुले। अघोरेभ्योऽथ घोरेभ्यो
अवतान् मां घोरभैरवः घोरघोरतरेभ्यो मां पायान्मन्मथ शङ्करे सर्वतः सर्वेभ्यो भोजनावसरे अवतु नमस्ते रुद्ररूपेभ्यो अवतु मां घोरभैरवः सर्वत्र सर्वदा कालं सर्वांगं सर्वभीतिषु हं यं रं लं वं शं शं सं हं लं क्षः अघोरकः अघोरास्त्राय फट् पातु अघोरो मां सभैरवः विस्मारितं च यत् स्थानं स्थलं यन्नामवर्जितं तत्सर्वं मामघोरो अव्यान्मामथा अघोरः सभैरवः भार्यान् पुत्रान् सुहृद्वर्गान् कन्यां यद्वस्तु मामकं तत्सर्वं पातु मे नित्यम् अघोरो माथ घोरकः स्नाने स्तवे जपे पाठे होमे व्याक्षः अघोरकः अघोरेभ्योऽथ घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यो सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः ॐ श्रीं ह्रीं क्लीं सौं क्ष्म पातु नित्यं मां श्री अघोरकः इतीदं कवचं गुह्यं त्रिषु लोकेषु दुर्लभं मूलमन्त्रमयं दिव्यं त्रैलोक्ये सारमुत्तमम् अदातव्यमवाच्यं च कवचं गुह्यमीश्वरी अपृष्टव्यमस्तोतव्यं दीक्षाहीनेन मन्त्रिणा अदीक्षिताय शिष्याय पुत्राय सरजन्मनि न दातव्यं न श्रोतव्यम् इत्याज्ञां मामकां शृणु परं श्रीमहिमानं च शृणु चाशशुवर्मणः अदीक्षितो यदा मन्त्री विद्यागृध्रो पठेदिदं सदीक्षित इति ज्ञेयो मान्त्रिका साधकोत्तमः यः पठेन्मनसा तस्य रात्रौ ब्राह्मे मुहूर्तके पूजाकाले निशीथे च तस्य हस्ते अष्टसिद्धयः दुःस्वप्ने बन्धने धीरे कान्तारे सागरे भये पठेत् कवचराजेन्द्रं मन्त्री विद्यानिधिं प्रिये सर्वं तत्प्रशमं याति भयं कवचपाठनात् रजः सत्त्वतमो रूपम् अघोरकवचं पठेत् वाञ्छितं मनसा यद्यत् तत्तत् प्राप्नोति साधकः कुङ्कुमेन लिखित्वा च भूर्जत्वचिरवौ शिवे केवलेन शुभक्षे च धारयेन्मूर्ध्नि वा भुजे यद्यदिष्टं भवेत् तत्तत् साधको लभते अचिरात् यद्गृहे अघोरकवचं वर्तते तस्य मन्दिरे विद्याकीर्तिधनारोग्य लक्ष्मीर्वृद्धिर्न संशयः जपेच्चाघोरविद्यां यो विनानेनैव वर्मणा तस्य विद्याजपं हीनं तस्माद्धर्मं सदा पठेत् अघोरमन्त्रविद्यापि जपन् स्तोत्रं तथा मनुं सद्यः सिद्धिं समायाति अघोरस्य प्रसादतः इति श्रीदेवदेवेशि अघोरकवचं स्मरेत् गोप्यं कवचराजेन्द्रं गोपनीयं स्वयोनिवत् इति श्रीरुद्रयामले तन्त्रे विश्वसारोद्धारे तन्त्रे अघोरसहस्रनामाख्ये कल्पे अघोरकवचं सम्पूर्णम्।